सुअपराह्नं भ्रातरः भगिन्यश्च। सुअपराह्नं गुरुमा। नमो नमः। नमो नमः। कुशलं वा? आम्, सर्वं कुशलं गुरुमा। उत्तमम्। एबे आमे कहिबा गत कालांशरे आमे कोन पढ़िथिले? गुरुमा कहिबी, गत कालांशरे आपण आमକୁ संस्कृत संभाषण विषय पढ़ाइथिले। बहुत बढ़िया। ताहले तमर मने अछि ना संस्कृत संभाषण विषय रे? आमे जो संस्कृत संभाषण विषयटी को पढ़िले, एई भली संस्कृत संभाषण विभिन्न पत्र पत्रिका किंबा पूर्वरु आमे पाइथिबा शिक्षा सुजनी संग्रह करी ताकू पढ़िबा एवं संस्कृत संभाषणर अभ्यास करिबा। ठीक अछि? आम गुरुमा। अस्तु। अद्यतन संस्कृत कालांशे भवतां सर्वेषां हार्दं स्वागतम्। अद्य वयम् अस्माकं संस्कृतपुस्तकस्य तृतीयपाठं पठिष्यामः। अधुना वयम् अस्माकं पुस्तकानि उन्मोचयामः। इदानीम् अहम् उच्चस्वरेण पठामि। सर्वे ध्यानपूर्वकं शृण्मः। अस्तु? आम गुरुमा। तृतीयपाठः। अहं विद्यालयं गच्छामि। अहं पाठं पठामि। अहं विद्यालयं गत्वा पाठं पठामि। अहम् अन्नं खादामि। अहं नगरं गच्छामि। अहम् अन्नं खादित्वा नगरं गच्छामि। छात्रः क्रीडति। छात्रः गृहं गच्छति। छात्रः क्रीडित्वा गृहं गच्छति। बालकः जलं पिबति। बालकः आगच्छति। बालकः जलं पीत्वा आगच्छति। कृषकः क्षेत्रं कर्षति। कृषकः गृहं गच्छति। कृषकः क्षेत्रं कृष्ट्वा गृहं गच्छति। वानरः वृक्षम् आरोहति। वानरः फलं खादति। वानरः वृक्षम् आरुह्य फलं खादति। पूजकः शिवं पूजयति। पूजकः प्रसादं ददाति। पूजकः शिवं पूजयित्वा प्रसादं ददाति। पुत्रः जनकं प्रणमति। पुत्रः विद्यालयं गच्छति। पुत्रः जनकं प्रणम्य विद्यालयं गच्छति। माधवः आचार्यं पश्यति। माधवः आचार्यं नमति। माधवः आचार्यं दृष्ट्वा नमति। केशवः पठनं करोति। केशवः भोजनं करोति। केशवः पठनं कृत्वा भोजनं करोति। अस्तु, समस्ते ठीक भाବରେ शुणी पारिले? उत्तमम्। एहिपरि भावे आमे पुस्तक पठनर अभ्यास करिबा एवं पाठ शेषरे तळे दिया जाइथिबा शब्दार्थ गुड़िकु मने रखिबा। ठीक अछि? धन्यवादः। वन्दे मातरम्।